जय दुर्गे। अतः दुर्गा सप्तशती प्रथमोध्याय। ओं प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंदः नंदा शक्ति रक्तवंतिका बीजम अग्निस्तत्वं ऋग्वेदः स्वरूपम श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोग। ओं नमो चंडिकायै। ओं ऐं मार्कंडेय उवाच सावर्णिं सूर्यतनयो जो मनु कथतेष्टमं निशामयं तदुत्पत्तिं विस्तराद् गदतो मम महामायामुद्भावेन यथा मन्वन्तराधिप स बभूव महाभागः सावर्णिस्तनयो रवेः स्वरचिसोन्तरे पूर्वं चैत्रवंश समुद्भव सुरथो नाम राजा भूत समस्ते क्षितिमंडले तस्य पालयतः सम्यं प्रजापुत्र निबौरसान् बभुभुः शत्रवोभूपा कुला विध्वंसिनस्तथा तस्य तैरभवत् युद्धमति प्रबल दण्डिनः न्यूनैरपि स तैर्युद्धे कुला विध्वंसिभिर्जितः तत सुपुरमायातो निज देशाधिपो भवत् आक्रांत स महाभाग स्तैस्तदा प्रबलारिभिः अमात्यैर्बलिर्विभुष्टै दुर्बलस्य दुरात्मभिः कोशो बलं चापघृतं तत्रापि सुपुरे ततः ततो मृगया बाजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामङ्गहनं वनं स तत्र श्रममद्राक्षित् द्विजवर्चस्य मेधसः प्रशान्त स्वापदाकीर्णः मुनिशिष्योपसो भीतं तच्छौ किञ्चित् सकालं च मुनिनां तेन सकृतं इतश्चेतस्य वीरचं तस्मिन् मुनि वराश्रमे सोचिन्तयत्वा तत्र ममत्वातुष्टचेतनः मद्भृत्यैस्तैरै सद्भृत्यैर्धर्मत्य वा न जाने स प्रधानो मे सुरहस्ति सदा मदः मम वैरिवशं जातः कान् भोगानुफलाप्स्यते जे ममानुगता नित्यं प्रसाद धनभोजनैः अनुवृत्तिं ध्रुवं तेद्यः कुर्वन्त्यन्यमहीभृताम् असम्यग् वयशीलैस्तै कुर्वद्भिः सततं वयं सञ्चिततोषि दुःखेन ख्यङ्कोशो गमिष्यति एतच्चान्य च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श स पृष्ठेस्तेन कस्वङ्भो हेतुश्चामगने त्रकः स शोकनिवं कस्मात् दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपते प्रणयोदितं प्रत्युवाच तं वैश्यं प्रशयावनतो नृपं समार्धि नाम वैश्यः मुपन्नो धनीनां कुले वैश्य उवाच पुत्र दारैर्निभक्तस्य धनलोभा दशाधुभिः विहीनश्च धनैर्तारैः पुत्रैः दाराय मे धनं वनमभ्यागत दुःखिः निरस्तसप्तबन्धुभिः सोऽहं न द्वेदि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दराणां चात्र संस्थितं किन्तु नु तेषां गृहे खे मम क्षेम किनुं सम्प्रतं कथं ते किनुं सद्वृत्ता दुर्वृत्ता किनु मे सुता जो निस्तजो उभाङ्लविधै पुत्रं दारा दिभिर्धनैः राज उवाच तेषु किं भवतः स्नेह मनुबध्नाति मानसं वैश्य उवाच एवमेतज्जथा प्राह
भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः अर्जै सत्यञ्ज पितृस्नेहं धनुर्लुब्धै निराकृतः पतिस्वर्जन हार्द्रांच हार्दिते स्वे भमे मनः किमते नाभिर्जानामि जाननपि महामते जत् प्रेम प्रवणं चितं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो हृदमेनस्य च जायते करोमि किं जन्न मनस्ते स्वप्रीति सुनुष्टुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रं तं मुनिं समुपस्थितं समाधेर्नाम वैश्यस्यो सचं पार्थिवसत्तमः कृत्वं तु तं यथा न्यायं यथार्हं तेन संवितम् उपविष्टौ कथा काशी चक्रतुर्वर्षे पार्थिवौ राज उवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय जन्मे मनस्य स्वचिताय ततं विना मम त्वङ्गत राज्यस्य राज्याङ्गे स्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेत् नन्मुनिसत्तमः अयं च निकृतं पुत्रै दारैर्भृत्यै तथोज्झितः स्वजने च संस्यक्त स्तेतुर्हार्दि तथाप्यतिः एवमेष तथा हञ्च द्वावप्यत्यन्तदुःखितौ दृष्टं तुषेऽपि विषये मम त्वाकृष्टमानसौ तत्त्व किमेतं बुहाभाग जन्मे हों ज्ञानिनोरपि ममास्यं च भवत्येषां विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग जातिं चैवं पृथं पृथं दिव्यान्धा प्राणिनः केचिद्राता बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनः स्तुल्यदृष्टयः ज्ञानिनं मनुजं सत्यं किन्तु ते नै केवलं जतो हि ज्ञानिनं सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यथेषां मृगपक्षिणां मनुष्याणां च यथेषां तुल्यमन्यतथो भयोः मनुष्याणां च जेतासां तुल्यं मन्यतथो भयं ज्ञानेऽपि सति पश्यैतान् पतगाञ्चावचञ्चुषु कणमोक्षादृतान् मोहात् पीडमानानपि क्षुधाः मानुषां मनुजं व्याघ्र साभिलाषाः सुतानुपतिः लोभात् प्रत्युपकाराय नान्वेतां किं न पश्यसि तथापि ममता वर्ते मोहर्गते निपातिताः महामाया प्रभावेन संसार स्थितिकारिणां तन्मात्र विस्मय कार्यो जोग निद्रा जगत्पते महामायां हरस्यैषां तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवीं भगवती सा बलाद् कृष्यं महामायं प्रजाच्छति तया विसृजते विश्वं जगदे तच्चराचरं शेषां प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्यां परमां मुक्ते हेतुभुजा सनातने संसार बंध हेतुश्च सैव सर्वे सरीसता राज उवाच भगवन् काहि सा देवी महामायेति जां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्यासं किं द्विजन् जत्प्रभावां च सां देवी जत्स्वरूपा जदुद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्म विदाम्बरः ऋषिरुवाच नित्यैव सा जगन्मूर्ति स्तया सर्वमिदं ततं तथापि तत्स मुत्पत्तिर्बहुधा श्रूयतां मम
देवानां कार्य सिद्ध्यर्थ मा विभर्वती साजदा उत्पन्नेति तदा लोको सा नित्याप्यभिधायते जोगनिद्रां जदार्विष्णु जगद्येकार्णवीकृते अस्तिर्जा शेषमभज कल्पान्ते भगवान् प्रभु तदा त्वावसुरौ घौरौ विख्यातौ मधुकैटभौ विष्णुकर्ममलो भूतौ हन्तु ब्राह्मणमुद्यतौ स नाभिकमले विष्णु स्थितो ब्रह्मा प्रजापतिः दृष्टं तावसुरं चाग्रौ प्रसूतं च जनार्दनं तुष्टाव जोगनिद्रान्ता मेकाग्रहृदय स्थितम् विवर्धनार्धय हरे हरिनेत्र कृतालयां विश्वेश्वरीं जगद्धात्री स्थिति संहारकारिणीं निद्रां भगवतीं विष्णुरतुलां तजस प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारः स्वरात्मिका शोधात्मक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्य जानुचार्य विशेषतः त्वमेव संज्ञं सावित्री त्वं देवी जननी परा त्वयि तर्जार्धते विश्वं त्वयि तत् सृजत्ये जगत् त्वयि तत् पाल्यते देवी त्वमच्छन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृति रूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महावेदा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणं त्वं सत्वं माश्वरीं त्वं हिंस्रं बुधिर्बोधलक्षणाः लज्जां पृष्टिस्तथा तुष्टिस्त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनीं घोरा गदिनीं चक्रिणीं तथा शङ्खिनीं चापिनीं बाण भुषुण्डी परिघायुधा सौम्यं सौम्य तराशेष सौम्यं भस्तुति सुन्दरी परोपराणं परमा त्वमेव परमेश्वरी जच्च किंचित क्वचित वस्तु सदसत वाक्यलात्मक तस्य सर्वस्य जा शक्ति सा त्वं किं स्तूयते तदां जया त्वया जगत् स्रष्टा जगत् प्राप्त्यतिजो जगत् सोऽपि निद्रावसंनीत कस्त्वां स्तोषु मिहेश्वरः विष्णु शरीर ग्रहण महो निशान एव च कारितास्ते जतो तस्व कस्तु शक्तिमान भवेत् सा त्वमित्र प्रभावै स्वै दारुद्रैव संयुक्तं मयरेतौ दुरीधर्षा वसुरं मधुकैटभौ प्रबधं च जगत् स्वामी नियतामच्युतो लघुः प्रबधं च जगत् स्वामी नियतामच्युतो लघु बोधस्य क्रियतामस्य हन्तुमेतौ महासूरै ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णु प्रबोधनार्थाय निहन्तु मधुकैटभौ नेत्रास्य नास्तिका बाहु हृदये व्यस्तथोरस निगम्यर्दशने तच्छौ ब्राह्मणा व्यक्त जन्मनः उत्तच्छौ च जगन्नाथ स्तया मुक्तो जनार्दन एकार्णव्यैः शयना दत्तस तदृशे च तौ मधुकैटभौ दुरात्मा नावती वीर्यपराक्रमौ क्रोधन रक्तक्षणावर्तु ब्रह्माणं जनितोद्यमौ समुत्थाय ततः प्राभ्यं जुजुथे भगवान् हरि 5 वर्ष सहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोत्मनौ महामाया विमोहितौ उक्त्यवन्तौ वरस्मतो विहतामिति के शवं
श्रीभगवानुवाच भवेतामद्य ते तुष्टौ मम बध्या ब्रुभावपि किमन्येन वरेणात्र एताविधि वृतं मम। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यं ताभ्यं गदितो भगवान् कमले क्षणः आवाञ्जयेन जत्रोर्वि सलिलेन परिप्लुता। ऋषिरुवाच तथेतुक्त्या भगवतो शङ्खचक्रगदाभृता कृत्वां चक्रेण वैच्छन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देवेस्तु भूयः शृणु वदिमि ते। ऐं ओं इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथम अध्याय। महालक्ष्मीर्देवता उष्णेक छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेद स्वरूपं श्री महालक्ष्मी प्रीत्यर्थ मध्यम चरित्र जपे विनियोगः। ओं ह्रीं ऋषिरुवाच देवासुर मबुधुजुध्यं पूर्णमद्य शतं पुरा महिषे सुराणां मदि देवानां च पुरन्दरैः तत्रासुरैर्महार्वीर्ये देवसैन्यं पराजितं जित्वां च सकलान् देवा निन्द्रो भूर्महिषासुरः ततः पराजिता देवा पद्मजोनिं प्रजापति पुरस्कृत्यं गदास्तत्र जत्रे स गरुडध्वजौ यथावृत्तं तयोस्त्वन्म हिषासुरचेष्टितं त्रिदशा कथयामासु हृदेवाभिभवविस्तरं सूर्येन्द्राग्न्य नीलेन्दुना जमस्यं वरुणंश्च च अन्येषां चाधिकारांश स्वयमेवाधितिष्ठति स्वर्गानिराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मनां एतत् वः कथितं सर्व मम रारि विचेष्टितं शरणं प्रपन्नास्मो बधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वंशांसि मधुसूदनं चकारं कोपसम्भुश्च भ्रुकुटिकुटिला ननौ अस्तु।